ఓకే. అందరికీ నమస్కారం. నా పేరు ప్రఖ్యాతి. నేను ఫోర్త్ క్లాస్ చదువుతున్నాను. మా అమ్మ పేరు శ్రీవల్లి, మా నాన్న పేరు ప్రవీణ్, మా శ్లోక మ్యామ్ పేరు సీతా మ్యామ్. ఈరోజు నేను 9th చాప్టర్ చెప్పబోతున్నాను. अथ नवमोऽध्यायः। राजविद्या राजगुह्ययोगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यः सूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगतं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधानाः पुरुषाः धर्मस्यास्य परं तपा अप्राप्य मां निवर्तन्ते वृत्ति संसारमत्मनि। मया ततमिदं सर्वं जगतव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि। पश्य मे योगमैश्वरन् भूतभर्तृ च भूतभृन्न च भूतस्थः ममात्मा भूतभावनः। यदाकाशस्थितो नित्यं वायुः सर्वत्र गौणः तथा सर्वाणि भूतानि मत्स्थानि च पधारय मत्स्थानि च पधारय मत्स्थानि च पधारय। सर्वभूतानि कौन्तेय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वाववष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरन् हेतुनानेन कान्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः ममाव्यय ममाव्ययमनुत्तमम्। परं भावमजानन्तः। ఇది నైన్త్ परं చాప్టర్. भावमजानन्तः మమ परं भावमजानन्तः మమ భూతమ मम भूतं मम भूतमहेश्वरम् मोघाशामोघकर्मणः मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्ते नन्द्यमनसा ज्ञात्वा भूतादिदमव्ययं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मां उपासते एकत्वेन पृथक्त्वेन बहुधा बहुधा विश्वतोमुखम् देवी सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि ఒక్క నిమిషం भासते ఒక్క నిమిషం మళ్ళీ చెప్పు. బహుదా విశ్వతోముఖం बहुधा विश्वतोमुखम् बहुधा विश्वतोमुखम् అహం अहम् अहं क्रतुरहं यज्ञः स्वधा ఉమ్, स्वदाहवामौषधं मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं पिताहमसि जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव चागतैर्भक्ता प्रभुस्साक्षी निवासः शरणं श्रुतद्रवप्रलये स्थानं निदानं बीजमव्ययं तपाम्यहमहं वश्यं गृह्णामृच्छुजमि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमवः पूतपापाः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यां दिवि देवभोगान् ते तन्भुक्त्वा मर्त्ययो ते तन्मुक्त्वा मर्त्यलोकं స్వర్గలోకం. स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रिधर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् येऽप्यन्य येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोर తల్లి తల్లి तेषां మళ్ళీ చెప్పు. ఏప్యన్య దేవత భక్తాః
येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का తేపి మా कृष्णा కాదు తేపి तेऽपि मामेव कौन्तेय హ్మ్. यजन्ते विधिपूर्वकम् अवजानन्ति मां मूढाः मानुष्यं तनुमाश्रितं परं కాదమ్మా అహం హి भावमजानन्तः సర్వయజ్ఞానాం अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च अतो मामभिजानन्ति तत्त्वेनां तस्य वन्ति ते यान्ति देवव्रतां देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्तिभयुतमश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यतो यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेव मोक्षसे कर्मबन्धनैः संन्यास योगयुक्तात्मा विमुक्तो मामुपैषसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः एव चन्ति तु मां भक्त्या मयि चेतेषु चाप्यहम् अपि चेत् दुराचारः भजते मामनन्यवात् साधुरेव समन्तव्यः सम्यग् व्यवसितो हितः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीति न मे भक्तः प्रणश्यति मां पादद्यपाश्रित्य येऽपि स्युत्पापयोनयः स्त्रियो वैशाखाः शूद्राः तेऽपि यान्ति पराङ्गतिं किं पुनर्ब्राह्मणाः पुण्याः भक्ता राजश्रेयस्तदा अनित्यमसकं लोकम् इमं प्राप्य भनस्व मां मन्मनाभव मद्भक्तः मद्याजीवा नमस्कुरु मामे वैशति युक्त्वैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः కొన్ని కన్ఫ్యూజన్స్ ఉన్నాయి నాన్న కొంచెం చూసుకో తర్వాత ఒకసారి ఫస్ట్ శ్లోకం చెప్పు इदं तु ते गुह्यतमं प्रवक्ष्याम्यसूयवे ज्ञानं विज्ञान ప్రవక్ష్యామ్యనస్ హా అంటున్నావు నువ్వు ప్రవక్ష్యామ్యన్న నువ్వు మ్యహ అంటున్నావు ఆ ఆ ప్రవక్ష్యామ్యనసూయవే అన్నసూయవే అక్కడ అంటే అసూయ లేనివాడు అని అర్థం ఓకే సో అనసూయవే హా చెప్తున్నావు అక్కడ తర్వాత ఒకసారి సెవెంత్ శ్లోకం చెప్పు సర్వభూతాని కౌంతేయ सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ పున विसृजाम्यहम् పునఃస్థాని కాదు పునఃస్థాని అక్కడ ప్రాణం లేదు ఓకే కల్పక్షయే ఓకే పునఃస్థాని మహాప్రాణం పెట్టద్దు 25th శ్లోకం ఒకసారి చెప్పు యాంతి దేవవ్రత దేవాన్ यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्याः यान्ति मद्याजिनोऽपि माम् ఓకే ఇందాక యాంతి దేవవ్రతాన్ దేవాన్ అన్నావు అక్కడ ఉన్న పెట్టావు ఇప్పుడు పెట్టలేదులే బానే ఉంది ఓకే ఓకే ఆ చిన్న కన్ఫ్యూజన్స్ చూసుకో బాగుంది ప్రొనౌన్సియేషన్ బాగుంది ఓకేనా